आगता अस्मि प्रणम्यन्ते स्वामी। जी पुरुषतत्व मनसा पश्चात् भवति। तर्हि नो चेत् अस्य यदि सम्यक् वह न भवति एक अपरः कस्य वर्गस्य संकोचः कः ऊष्माणवर्गः इत्यपि अनुसन्धेयं। यतोहि तत्सर्वं प्रतिज्ञा अनुनासिक्या पाणिनीयाः भवति न वा? जी कस्य मते किं भवति इत्येव उपदेशाद्युच्चारणम् इत्यादिवत् आप्तवाक्यत्वात् तत्र बहु न मीमांसितव्यम्। शैवैः ये प्रकृतितत्त्वं प्रकृतिपुरुष इति अनयोः एनं विहाय परात्रिशिकादौ अपरः क्रमः अन्यः क्रमः यथावत् विद्यते। ओम पंचाशद्वर्णभेदैर्विहितवदनतो हतयुक्षिवक्षो देशां भास्वत्कपरद्दा कलितशशिकला मिन्दुकुन्दावदाता अक्षस्रकुम्भचिन्ता लिखितवरकरां ग्रीक्षणामं छाकल्पां भारतीं तां नमामि। स्तुमस्त्वां वाचमव्यक्तां हिमकुन्देन्दुरुचषां कदम्बमालां विप्राणामापाददललम्बिनीम्। अद्य पंचमः श्लोकः। जी पंचमः श्लोकः। ये सर्वं अधीत्य पूर्णमण्डलाक्षरम् इत्यस्य पारायणं कृते सति अस्य अवस्थात्रय विवेके और तुरीये च अवस्थितिः उपक्रमः सम्यक् बोधगम्यः भवति, सम्यक् अनुभूयते। बोधगम्यः बुद्ध्याद्यतीतविषयत्वात् बोधगम्यः मन्दानां प्रवेशः नास्ति, बुद्धितत्त्वपरिमितानाम् अत्र प्रवेशः नास्ति। ज्ञानक्रिये न सुशिवस्य सदा शिवेशाौ अन्तर्बहिष्टनियताङ्गपदौ क्रमेण कुत्र लिख्यते चतुर्थाभिः अत्र सदाशिवः सकलु बिन्दुमयस्तवर्गः इति आरभ्यते। तवर्गः तत्रेश्वराङ्गमयमान्तरधाम योग्यः तत्रेश्वराङ्गमयमान्तरधाम। भगवन् जी दिवाकर जी संप्राप्तः है। प्रणम्यन्ते स्वामी चरण अत्रैव। नारायण नारायण। सादाशिवः सकलु बिन्दुमयस्तवर्गः सदाशिवः सकलु बिन्दुमयस्तवर्गः तत्रेश्वराङ्गमयमान्तरधाम योग्यः तत्रेश्वराङ्गमयमान्तरधाम योग्यः। अस्य वृत्तिं पठ्यताम्। अन्वयः सदाशिवः बिन्दुमयः सकलु बिन्दुमयः तवर्गः तवर्गः बिन्दुमयः तवर्गः कारादि क्रमेण ऊष्माणानां श शुद्ध विद्या ईश्वर सदाशिव सकार इत्यस्य तकारे तका तवर्ग संकोचः इति पुरा गते ह्यः अस्माभिः
पठितम्। तत्र ईश्वरांग तवर्गः सदाशिवः। जी सवर्गः तवर्गस्य तवर्गस्य सकार संकोचः तवर्गस्य संकोच एव सकारः भवति इति जी आगमिकरीत्या यस्तने जी परिद्योः वा जी जी यस्तने जी साधितम् अस्ति। जी तत्रेश्वराङ्गमयमान्तरधामयोग्यः तत्र ईश्वरो बहिरुन्मेषः निमेषो अन्तः सदाशिवः इति उक्त्या ईश्वराङ्गमयम् आन्तरधाम योग्यः तत्र तवर्गे ईश्वरः अन्तर्मुखतया अर्थात् अहमतिरिक्तः इदं अहन्तया इदमंशम् आक्रामते। ज्ञानक्रिये न सुशिवस्य सदाशिवेशाौ ज्ञानक्रिये न तु येन शिवस्य सदा शिवस्य शिवेशः सदाशिवेशाौ सदाशिव ईशौ अन्तर्बहिष्टनियताङ्गि पदौ अंतर्बहिश्च नियता अन्तर्बहिष्ट नियताङ्गिपदौ नियताङ्गि क्रमेण पदौ क्रमेण अच्छा सदाशिवः ईशः न तु एतौ शिव ज्ञानक्रिये न असौ ज्ञानक्रिये पुरा एकवारं ज्ञानं क्रिया ईश्वरस्य ज्ञानं च सदाशिवस्य भवति इति प्रोक्तं। जी यस्सु इति स्थाने तु इति सृष्टतरः प्रतीयते। जी जी सुशिवस्य यद्वा शिवस्य ज्ञानक्रिये न सिद्ध्यतः ज्ञानक्रिये न भवतः जी ज्ञानक्रिया क्रिया स्त्रीलिङ्गं भवति न भवतः ज्ञानक्रिये न स्तः ज्ञानं भवति सदाशिवस्य क्रिया भवति ईश्वरस्य शिवस्य न भवन्ति। अन्तर्बहिष्टनियताङ्गि पदौ क्रमेण अङ्गी नियत यत् तस्य तत्र अङ्गः भवति बहिकक्ष्यात् अङ्गपदम् ईश्वर बहिकक्ष्याङ्गिपदं तस्य क्रियास्वभावात् और सदाशिवः अन्तः अङ्गः तस्य नियत यस्य यः स्वभावः नियतः तदनुसारेण अङ्गी तस्य बहिः अन्तः इति अङ्गक्रमेण ज्ञान सदाशिवस्य ज्ञानं भवति ईश्वरस्य क्रिया भवति। ज्ञानक्रिये इति तु मन्ये समासानुरोधेन छन्दानुरोधेन वा तत्र अर्थक्रमः बलीयान् भवति इति न्यायेन ज्ञानः सदाशिवस्य नियतः शक्तिश्च क्रिया च ईश्वरस्य इति संक्षिप्तोऽर्थः। ननु शिवस्य ननु इदानीं अच्छा इतः पूर्वम् इदानीं बाह्ये ज्ञानेन्द्रियप्रतिपादक तवर्गसङ्कोच त्यागरूपस्य सकारस्य तवर्गसङ्कोच त्यागरूपः सकारः सङ्कोचत्यागः संकोचत्यागः तस्य संकोचः तवर्गस्य संकोचः सकारः यदानीं बिन्दुमयः त्यक्तसंकोचः तदानीं सदाशिवः तवर्गः सकार एव यतोहि संकुचितः तवर्गः सकार एव भवति। तत्र कया प्रक्रिया भवति तत्र आगमशास्त्रम् एव परिशीलनीयं। व्याकरणदृशा तु एवं न भवति। स्तोश्चुनाश्चुः स्थानित्व सामान्य स्थानी अन्तरतमत्वात् स्थाने अन्तरतम इति सूत्रं वर्तते। तो येषां स्थानादिसामान्यात् कदाचित् तकारस्य संकोचः सकारः भवति इति व्याकरणरीत्या अपि रामसलाही महाभागाः साधितुं शक्नुवन्ति। अस्माभिः तु सिद्धस्वतन्त्राणात् मतम् एव तावत् विश्वस्य एवं मोहनीयम्। जी सकारस्य सदाशिवकलायाः सतोपि बहिः तस्य प्राधान्य अनौचित्यात् ईश्वराङ्गत्वम् अन्तःपदे रेपाक्षरत्यागरूपस्य शकारस्य ईश्वरकलायाः सदाशिवाङ्गत्वम् इति उत्पादयति।
सदाशिव इत्यादि। बिन्दुमयः त्यक्तसङ्कोचः इत्यर्थः। तवर्गः स खलु सकारः खलु स खलु सकारः खलु असौ सकारः सदाशिवस्वभावः। अन्तरधाम योग्यः स्वप्नलक्षण ज्ञानकक्षा समुचितोऽयं सकाररूपः सदाशिवस्वभावः। तत्र बाह्यपदे क्रियाप्रधाने ईश्वराङ्गम् ईश्वरस्य अङ्गमेव। क्रियापदेन अज्ञानांशस्य न्यग्भावः। अत्र उपपत्तिमाः सदाशिव ईशौ शिवस्य ज्ञानक्रिये। ननु शिवस्य ज्ञानशक्ति लीला स्वरूप सदाशिवः क्रियाशक्तिविलासरूपः ईश्वरः अस्तु। प्रकृते का नाम उपपत्तिः इत्यत्राह एतौ सदाशिव ईशौ क्रमेण अन्तर्बहिश्च नियताङ्गिपदौ सदाशिवस्य अन्तःकक्ष्या नियतम् अङ्गिपदं तस्य ज्ञानस्वभावः। ज्ञानस्य च अन्तःपदे प्राधान्यात् बहिःकक्ष्या तु अङ्गपदम्। ईश्वरस्य बहिःकक्षाङ्गिपदं तस्य क्रियास्वभावात्। क्रियायाश्च बाह्यपदे प्राधान्यात् तस्य अन्तःकक्ष्या तु अङ्गपदम्। अतः रेफसङ्कोचत्यागरूपस्य शकारस्य ईश्वरकलायाः तत्र अङ्गत्वमेव इति विवेकः। ಇದು ಸ್ಪಷ್ಟಮೇವ जी तस्मिन् स्वमनसा किमपि न योजनीयं। जी वक्ष्यति गुरोः प्रसादात् यस्य सर्वे तत् कालुष्यादिकं क्षमितं संशयादिकं तेनैव आसादनीयम्। अन्यथा अव्यपदेश्यम्। मन्ये सिद्धस्वतन्त्रानन्दनाथेन स इदानीं तेन माण्डुक्योपनिषद् अधिगतं स अलक्षणमचिन्त्यम् अव्यपदेशम् एकात्मप्रत्ययसारं तु अव्यपदेश्यम् इति पदेन स तु निराशः इति व्यपदेश्यत्वमेव नास्ति। तर्हि कथं वा शिक्षयेत्, कथं वा ज्ञापयेत्? तदानीं भगवान् तदानीं परमेश्वरः मातृकाक्षराकारेण, यतोहि सर्वापि शब्दस्य महाप्रमाणभूतत्वं श्रीचक्राकारं मातृकाचक्रं तस्य पुरतः आविष्कृत्वा एनं शास्त्रम् उपदिदेश। अग्रिमं श्लोकं पठ्यताम्। अङ्गताः योग्यः चापपञ्चक बिन्दुमयी चापपञ्चक व बिन्दुमयी शक्ति। श्लोकसम्बन्धः किमस्ति? श्लोकसम्बन्धः जी सदाशिवकलायाः अन्तःप्राधान्यम् ईश्वरकलायाः बहिःप्राधान्यम् इति उक्तम्। इदानीं शक्त्याः कलायाः इच्छात्मिकायाः साम्येन तदुभयमूलतया बहिरन्तरपि प्राधान्यम् इति प्रतिपादयति। तत्र शाक्तोपायपरत्वात् शक्ति यथा शिवदृष्टि इत्यस्मिन् अस्माभिः शिवस्य एव चिदात्मकत्वं सर्वात्मकत्वं च कथितम्। अत्र देव्याः एव भगवत्याः शक्तेरेव सर्वात्मकत्वं साधितम् अस्ति। एकैकं लक्ष्मीधर्याः यस्य लक्ष्मीधरी पठ्यतां सवित्रीभिर्वाचां षष्ठमणिशिलाभङ्गिरुचिभिः इत्यस्य लक्ष्मीधरी टीका पठ्यताम्। अकारादिवर्णानां 80 लक्षयोजनं मण्डलं भवति। तद्गुणितम् आकारस्य ततोपि अधिकं टीकारस्य। एवं सति ये सर्वं व्याप्य मातृकाक्षराणि सर्वं सृष्टिजातम् अधितिष्ठन्ति। इच्छापपञ्चकवबिन्दुमयी शक्तिः इच्छापपञ्चकवबिन्दुमयी शक्ति ज्ञानक्रिया समपदं खलु सोऽभयात्मा ज्ञानक्रिया समपदं खलु सोऽभयात्मा बिन्दौ समुन्मिषति सर्गपदे क्रमेण बिन्दौ समुन्मिषति सर्गपदे क्रमेण
संसृष्ट्या परिसमाप्तितयोर्विभाव्या संसृष्टिरा संसृष्टिया विभाव्य परिसमाप्तितयोर्विभाव्यः इच्छा पुरा प्रोक्तं यत् शक्तिः तत्र वृत्ति इत्यस्मिन् शक्तिः इच्छात्मिका वर्तते। सा इच्छा पपञ्चक बबिन्दुमयी ह शक्तिः। अत्र पभ बभ म इति बकार बिन्दुमयी शक्तिः इच्छा पकार यत् पवर्गस्य संकोचमयी ह इति शक्तिः अत्र अभिप्रेतम्। ज्ञानक्रिया समपदं खलु सोभयात्मा। सा शक्तिः ज्ञानक्रिये ज्ञानपदेपि क्रियापदेपि समत्वेन अवस्थिताः। बिन्दौ समुन्मिषति सर्गपदे क्रमेण क्रमेण बिन्दौ समुन्मिषति तस्य मेषः भवति। संसृष्टिरापरिसमाप्ति तयोर्विभाव्या तयोः ज्ञानक्रिया इति तयोः संसृष्टिः अपरिसमाप्ति लयपर्यन्तं यद्वा तत् लयपर्यन्तम् एवं विभावनीयम्। संसृष्टिः त्रिपुरी प्रमातृ प्रमेय रूपे परिसमाप्तिः परिसमाप्तिपदे विभाव्यः सर्वत्र पदे परिसमाप्ति आपुलिरि इत्यनेन अपरिसमाप्ति सर्वत्र पदे व्याप्तिपर्यन्तं यावत् व्याप्नोति तावत् तस्य संसृतिः विभाव्या। पूर्वत्र नैव हि परो अच ये जातम् जी सृष्टिरापरिसमाप्ति तयोर्विभाव्या। इदानीं विसर्गपदे विद्यादिक्रमेण बिन्दून्मेषे प्रवृत्ति सति असौ बिन्दून्मेषः क्रमप्रवृत्तिशाली यावत् सर्वमपि पदं व्याप्नोति। अग्रे पठ्यतां यावत् सर्वमपि पदं व्याप्नोति तावत् विसर्गगन्धस्य अनुवृत्तत्वात् बिन्दुविसर्गयोः संसृष्टिरेव न बिन्दोः एकाधिपत्यम् इति व्युत्पादयति बिन्दौ इत्यादि। तत्र केचन दुरूह स्थलाः सन्ति तेषाम् एव विचारः करिष्यामः। अन्यथा तु पाठेन अन्यत् सर्वं प्राञ्जलं सर्वेभ्यः अधिगन्तुं शक्यते। जी जी इच्छा पपञ्चकं बहिः पठ्यतां इच्छा इदानीं बिन्दौ इत्यादि सर्गपदे क्रमेण बिन्दौ समन्वे सर्गपदे क्रमेण बिन्दौ इदानीं तत् पठितं तत्रैव बिन्दौ इत्यादि सर्गपदे क्रमेण बिन्दौ समन्विषति सति अस्य पूर्वं शक्तेः ज्ञानक्रियात्मकत्वम् उभयपदत्वं कथमस्ति इत्यस्य विचारः भवति। शक्तिः अशक्तिः हकारप्रतिपाद्या शक्तिदशा इच्छा स्वभावा। सा इच्छाशक्ति ज्ञानक्रिया समपदं ज्ञानक्रिययोः साधारण्येन मूलपदम्। जी इच्छां विना विज्ञानमपि न वर्तते क्रियापि न वर्तते इति ज्ञानक्रिययोः इच्छैव अन्तरं कूटस्थं रूपम्। अत एव सा उभयात्मा उभयस्य ज्ञानस्य क्रियाश्च आत्मा मूलस्वरूपम्। अतस्तस्याः ज्ञानपदे अन्तःक्रियापदे बहिश्च प्राधान्यम् एव नाङ्गत्वम् इति भावः। इदानीं विसर्गपदे विद्यादिक्रमेण बिन्दुन्मेषे प्रवृत्ते सति असौ बिन्दुन्मेषः क्रमप्रवृत्तिशाली यावत् सर्वमपि पदं व्याप्नोति तावत् विसर्गगन्धस्य अनुवृत्तत्वात् बिन्दुविसर्गयोः संसृष्टिरेव न बिन्दौ रेखाधिपत्यम् इति व्युत्पादयति बिन्दौ इत्यादि। सर्गपदे क्रमेण बिन्दौ समन्विषति सति आपरिसमाप्ति सर्वत्र पदे बिन्दुव्याप्तिनिष्पत्तिपर्यन्तं तयोर्बिन्दुविसर्गयोः संसृष्टिः त्रिपुटी रूपे पदे क्वचित् बिन्दुन्मेषः क्वचित् विसर्गस्फुरत्ता इति संसृष्टिः विभाव्य ऊहनीयः। अयमर्थः शुद्धविद्या प्रमात्री वेद्यानाम् इन्द्रियप्रकाश निमज्जनेन वेद्यांश एव चिदुन्मेषः इन्द्रियाणां प्रमातृपदे निमज्जनाभ्यास पाटव अभावात् इन्द्रियादिकेषु
उत्तरोत्तरपदेषु भेदस्य अप्रशमात् विसर्गस्य स्फुरत्ता इति बिन्दुविसर्गसंसृष्टिः। ईश्वरदशायां शुद्धविद्योत्तरपदत्वात् प्रमेयेषु बिन्दून्मेषः चिदुन्मेषः सिद्ध एव। विशेषस्तु विशेषस्तु स्वात्मीकृत स्वविषयाणां कर्मेन्द्रियाणां देहात्मकप्रमात्रपदे निमज्जनम्। स्वात्मीकृत स्वविषयाणां ज्ञानेन्द्रियाणाम् आत्मरूपे प्रमात्रपदे निमज्जनम्। तत्प्राधान्येन अपाटवमेव अप्रधानम्। अतः तदादि उत्तरपदे भेदस्फुरत्ता इति विसर्गसंसृष्टिः। सदाशिवदशायाम् ईश्वरदशापर्यन्त चिदभेदोन्मेषः सदाशिवदशायाम् ईश्वरदशापर्यन्तं यत् उन्मेषः सिद्ध एव। चिदुन्मेषः सिद्ध एव। विशेषस्तु स्वात्मीकृत स्वविषया कर्मेन्द्रियाणां देहात्मकप्रमातृपदैः निमज्जनं। स्वात्मीकृत स्वविषयाणां ज्ञानेन्द्रियाणाम् आत्मरूपे प्रमात्रपदभागे निमज्जनं तत् प्राधान्येन अपाठवम् एव अप्राधानम्। अतस्तद्यदुत्तरपदे अभेदस्फुरत्ता इति विसर्गसंसृष्टिः सदाशिवदशायाम् ईश्वरदशापर्यन्त चिदभेद उन्मेषः सिद्ध एव। विशेषस्तु स्वामीकृतगेयानां ज्ञानकरणानां विश्वमयस्य च स्वप्रमातृपदे निमज्जनं। तस्या अपि दशायाः भेदसन्धाद् विसर्गस्पर्शः शक्तिदशायां तु विश्रमरूपत्वादपरिचिन्नायाः एव भेदसाम्राज्यम् इति तात्पर्यम्। तं बिन्दून्मेषपदे विसर्गानुवृत्ति तारतम्य विवेक शुद्ध विद्यादित्वानां प्रस्फुटज्ञानकारणम् इति तस्य कर्तव्यत्वेन चोदना। शुद्ध विद्यादिषु पूर्वत्र नैव हि परो नियतः परत्र पूर्वत्र नैव हि परो नियतः परत्र पूर्वो भवेत् नियत एव शशादिवृन्दे पूर्वो भवेन् नियत एव शशादिवृन्दे एकत्र संविदुदयेऽप्यपरत्र भासा एकत्र संविदुदयेऽप्यपरत्र भासः एकत्र संवित्पदेऽप्यपरत्र भासः एकत्र संविदुदयेऽप्यपरत्र भासः। अग्रे पठ्यताम् अन्तिमवाक्यमस्ति। तस्या इतीदमथवा सममेव बिन्दुः। तस्या अतीदमथवा सममेव बिन्दुः। इतीदम् अथवा सममेव बिन्दुः। पूर्वत्र नैव हि परो नियतः परश्च। पूर्वत्र शशादिवृन्दे प्रतिपाद्ये शुद्धविद्यादिवृन्दे पूर्वत्र शुद्धविद्यादौ पूर्वदशायां परः परदशा नैव हि नियतः न नियतः। परत्र पूर्वो भवेत् नियत एव शशादिवृन्दे। यतो हि शशादिवृन्दे सति एव येषां पूर्वे सति एव अपरः नियतः भवति। तत्र पौर्वापर्यं तावत् प्रोक्तम्। एकत्र संविदुदयेऽप्यपरत्र भासः तस्या इतीदमथवा सममेव बिन्दुः। बिन्दुः एकत्र एकस्मिन् यदि एकस्मिन् अर्थात् सदाशिवदशायाम् ईश्वरदशायां वा संविदः उदयः भवति अपरत्र भासः तस्या इतीदमथवा सममेव बिन्दुः। बिन्दोः समत्वेन यद्वा शक्तेः समत्वेन उभयत्र अवस्थितिः द्वेधा समाधीयते। एकत्र एकस्मिन् यदि संविदुदेति अन्यस्य आभासः भवति। यद्वा उभयत्र बिन्दुः समत्वेन अवस्थितः।
श सकारादि अक्षरचतुष्टयाधिष्ठातुरीश्वरस्य बहु अक्षरसन्निवेशवती दशा अचयेतो इदानीं वेद्योपक्रमेण संविदुदये क्रमं विना वेद्यादि प्रतिपादकं सर्वमपि शसादिवृन्दं संवित् निर्घाटप्रसरणेन निरबाधप्रसरणेन युगपदेव संकोचं त्यजति इति पठ्यताम्। पक्षान्तरमपक्षिपति एकत्र इति एकत्र वेद्यभागे संविदुदये सति अपरत्रापि प्रमाणादिपदे ये सर्वत्र अत्र पूर्व अपरत्रित्यनेन प्रमात प्रमाण प्रमाण त्रिपुट्याः अत्र उल्लेखः ग्रहणम् अस्ति। तस्याः संविदो भासः इति भासः प्रवहन्ति इति शेषः। इदं शशादिवृन्दं शशादि अक्षरचतुष्टयम् अथवा पक्षान्तरेण सममेव युगपदेव बिन्दुः बिन्दुशब्देन त्यक्तसङ्कोचः सङ्कोचत्वं लक्ष्यते त्यक्तसङ्कोचो भवति इति शेषः। अयमर्थः वेद्यपदोपक्रमणे क्रमेण बिन्दु उन्मेषे शुद्धविद्यादिदशानां कलाविलम्बापेक्षः क्रमो न नियतः। क्वचित् प्रमातरी भाग्याधिके शक्तिपातस्य तीव्रतया शुद्धविद्यादिदशानां निर्विलम्बेन क्षणादौ आविर्भावः युगपदेव सम्भवति। क्रमेण ईश्वरतापदम् द्विधा वर्तते। एकस्तु सर्वं ममायं विभवा इत्येवं परिजानता विकल्पप्रसरेपि महेशता तीव्र शाम्भवावेश संपन्नस्य तीव्रतम शक्तिपातेन एवं विधा प्रत्ययः भवति। अन्येषां तु इतरेषां क्रमेण ईश्वरतापदम् तदैव विलम्बित निर्विलम्बेन क्षणादाविरोह युगपदेयो भवति। केचित् तु क्रमापेक्षया शनैः सम्भवति इति पक्षद्वयम् अत्रानुसन्धेयः। स्पष्टं? जी जी जी। इदानीं शकारादि अक्षरचतुष्टयाधिष्ठातुः ईश्वरस्य बह्वक्षरसन्निवेशवती दशारयुग्मरूपे पशुजागरक्रमे पशुजागरचक्रे कथं सन्निवेश औचित्यम् इत्याशङ्क्य तदुपपादयति। जाग्रत शिवस्य पशुजागरयुक्तदैशम् जाग्रत शिवस्य पशुजागरयुक्तदैशन् अन्तर्दशारमिह कोणगतं बहुत्वम् अन्तर्दशारमिह कोणगतं बहुत्वम् भेदोदयोल्लसित मेतदभेदकोट्याम् भेदोदयोल्लसितमेतदभेदकोट्याम् प्राप्नोति संग्रहमिदं प्रतिपदरहस्यम् प्राप्नोति संग्रहमिति प्रतिपदरहस्यम्। प्राप्नोति संग्रहमिदं प्रतिपदरहस्यम्। शिवजागरे सायां तदैष ऐषम् अन्तर्दशाम्य कोण तर्हि एव ये ऐष जागृत पशोः नानात्वात् पशुः एकस्मिन् शिवस्य जागृत अवस्थायां नाना पशूनां जागृत अवस्था संबन्धात् तत्र कोणगतत्वम् अन्तर्दशारे कोणगतं बहुत्वं दशधा अत्र विभागः जायते। पशुजागर पशु शिवजागृत पशुजागर अनयोर अन्वयेन अंतरदशारे बहुत्वं भवति अर्थात नानात्वं कोणानां नानात्वं भवति। भेदोदयोल्लसितमे तद अभेदकोट्यां ये यथा शिवदृष्ट्याम् अस्माभिः प्रोक्तं यत् शिवस्य प्रभवेन
शिवस्य प्रभावेण अभेदेपि भेदः भवति, भेदेपि अभेदः भवति। अहं तेषु न ते मयि भेदस्य उदयात् उल्लसितम् एतत् अभेदकोट्याम् एतत् अर्थात् अंतर्दशारे यत् गुणानां नानत्वं जागृतावस्थायाः पशुजागृतावस्थाया अन्वितत्वम् एतत् प्राप्नोति संग्रहमिदं प्रतिपदरहस्यम्। ये अस्य अभेदकोट्यां प्राप्नोति एतावत् तस्य प्रतिपादनरहस्यं प्रतिपाद्यन्त प्रतिपद्रहस्यं प्रतिपादनरहस्यम् इति वा ज्ञानरहस्यं ज्ञानरहस्यं प्रतिपदरहस्यं ज्ञानरहस्यं जागृत इत्यादि जागृत इत्यादि कुत्र कुत्र पठ्यते? हाँ, जागृत इत्यादि शिवस्य जागृतावस्था पशुजागरावस्थया युक् योगिनी यतः श्लिष्टमित्यर्थः। अच्छा, युग योगिनी, श्रेष्ठ युग योगिनी, पशुजागृत अवस्थया युग योगिनी, अवस्थाया योगिनी, ये योगिनी नाम कदाचित् ये योगिनी दशा नास्ति, योगिनी जागृत अवस्थायाः योगिनी संयोगः यतः श्लिष्टम् इत्यर्थः। जी, तस्मात् कारणात् यदि जागृत अवस्थायां यदि जागरस्य पशुजागरावस्थायाम् अन्वयः न स्यात् तर्हि अस्य जागृतावस्थायां ख्यातिरेव न भविष्यति। तर्हि एव भवति यदि न ख्यातिरेव अवशिष्यते तर्हि एव अवशिष्यते, यतोहि शिवस्य जागृतावस्था पशुः जागृतावस्थायाम् अनुगतं तेन संयुक्तम् अस्ति। तस्मात् कारणात् अंतर्दशारं दशेन्द्रिय सन्निवेश पदं व्याप्य दशारं ऐशम् ईश्वराधिष्ठात्रकं यह ईश्वराधिष्ठात्रके दशारसपदे भेदोदयोल्लसितं भेदविजृम्भणेन समुदञ्चितं यत् कोणगतं बहुत्वं कोणबाहुल्यम् एतत् अभेदकोट्याम् अभेदपक्ष आविर्भावः। कोणबाहुल्यम् एतद् अभेदस्य कोट्याम् अभेदपक्ष आविर्भावः। संग्रहम् अभेदपदोचितं बाहुल्यत्यागं प्राप्नोति इति प्रतिपद्रहस्यं ज्ञानरहस्यम्। अयमर्थः विसर्गव्याप्तौ सकलभेदसमुजृम्भस्थले चतुर्विंशत्यक्षरात्मके स्पर्शकदम्बके पंचवर्ग संविभक्ति पंचवर्ग संविभक्तम् यत् पंचांगकं पदं चतुरस्रे दशारयुग्मस्य चतुर्षु कोणपञ्चकेषु व्यवस्थितम्। अत्र एवं मोहनीयं भवति, यदा जागृत खंडे स्वप्न खंडे और तस्य पूर्वं किम् आसीत्, स्वप्न खंडे सुषुप्ति खंडे तत्तत् आवर्णेषु अक्षराणां वर्णानां व्यवस्था भिन्नं भिन्नं भवति। इदानीं तुरीय विपेक्षया तुरीयावस्था तुरीय एव स्वप्न शिवजागरः भवति। अतएव चतुर्दशविंशति भगवत्याः यत् चतुर्विंशति स्पर्शकदम्बकः भवति दक्षभागः जागृतावस्था सम्बन्धी, तस् पशुजागर शिवजागरे तु भेदसङ्ख्ये सति तत्र युग्मचतुर्षु कोणपञ्चकेषु व्यवस्थितम्। पशुजागर शिवजागरे तु भेदसंख्ये सति चतुरस्रपदं पारिवर्णचतुष्टयम् अकारत्वेन परिणमति। अत्र बहु अवधानम् अपि अकारादिचतुष्टयम् अकारत्वेन परिणमति। पवर्गस्य संकोच एव अकार इति पुरा प्रोक्तम्।
तवर्गश्च हकारे अन्तर्भवति बहिर्दशाण हकारे अन्तर्भवति अवशिष्टकोणपञ्चकगतश्च वर्गः शकारेण परिणमति अन्तर्दशारे कोणपञ्चगत अष्टवर्गः शकारत्वेन परिणमति अवशिष्टहकाररूपेण परिणामिनी पवर्गे च सम्बन्धम् उपलभ्यते कोणपञ्चक गतस्तवर्गः सकारो हकाररूपेण परिणामी पवर्गे च सम्बन्धम् उपलभ्यते प्रमातृकक्षायां च वक्ष्यमाण आगे पठ्यताम् प्रमात्र बहिर्दशार अवशिष्टकोणपञ्चक प्रमात्र इति कुत्र अंतर्दशारे कोणपञ्चकगत गतः टवर्गः शकारत्वेन परिणमति अवशिष्टकोणपञ्चकगतः तवर्गः सकारत्वेन परिणमति मकारः हकाररूपेण परिणमति परिणामिनि पवर्गे च सम्बन्धमुपलभते प्रमात्रकक्षायां च वक्ष्यमाणत्रिकोणबिम्बे सम्बन्धम् उपलभते इति विसर्गपदे बिंदु आविर्भाव प्रक्रिया चतुरस्रदशार युग्मरूपं चक्रत्रयं कोणचतुष्टयाकारेण परिणमति चतुरस्र दशार युग्मरूपं चक्रत्रयम् अच्छा कोणचतुष्टयाकारेण परिणमति विसर्गपदे बिंदुपदे च वर्णानां कोणानां च ऐकरूप्येण भवितव्यम् इति ये मन्यन्ते ते भेदाभेद दशयोरपि अविशेषं प्रतिपद्यन्ते इति अहम् बाहुल्यत्यागं प्राप्नोति इति प्रतिपदरहस्यं ज्ञानरहस्यम् यः पार्थिवे चिदुदयः सरिषुद्धविद्या यः पार्थिवे चिदुदयः स हि शुद्धविद्या यः प्राकृते स पुनरीश्वरता किलाण्डे यः प्राकृते स पुनरीश्वरतः किलाण्डे मायिके सतु सदा शिवते विषादे यो मायिके सतु सदा शिवते विषादे त्रैरोप्यधीरतिरहस्यतमं गुरूणाम् त्रैरूप्यधीर्यरहस्यतमं गुरूणाम् पार्थिवे इत्यादि पार्थिवाण्डे पार्थिवः किं भवति पार्थिवे इत्यादि बहिरेन्द्रिय विषयरूप पार्थिवाण्डे चिदुदयः यः पार्थिवे चिदुदयः प्रमेये यत् चैतन्यस्य उदयः तत् किं भवति यः पार्थिवे चिदुदयः शुद्धविद्या भवति शुद्धविद्या पार्थिवे नाम चैत्य जाते चैत्ये अतिरिक्ते चैत्ये यदानीं किंचित् ऊनतां प्राप्नोति चैत्यम् ऊनता प्राप्नोति चैत्य तदानीं भवति शुद्धविद्या दशा यः पार्थिवे इतः मम मैक् म्यूट् करिष्यते श्रीचरण अतिथयः आगताः शब्दः रामसलाही आगतः सहि शुद्ध विद्या जी पार्थिवे यत् विषयेन्द्रिय सन्निकर्षजन्य यत्र बहिर्मुख अवस्था भवति तस्याम् अवस्थायां चैतन्यस्य उदयः भवति यस्मिन् सम्पूर्णं चैत्यजातं प्रविलाप्यते तदानीं शुद्धविद्या उदेति यः प्राकृते स पुनरीश्वरता किलाण्डे अंडे ये पार्थिव मायीय एवं त्रिविधम मंडम भवति आगमेषु तो अंडे प्राकृते अंडे यः नाम यः चिदुदयः चैतन्यस्य उदयः भवति तस्य ईश्वरता इति नाम भवति मायीय अंडे त्रिधा भवति पार्थिवाण्डं प्राकृताण्डं
मायीय अंडं ब्रह्माण्डे त्रिधा विभागः क्रियते शाक्तागमे शैवागमेषु पार्थिवाण्डं द्वितीयः भवति प्राकृताण्डं तृतीयः भवति मायिकाण्डं मायिकाण्डं यः पार्थिवाण्डे चैतन्यस्य उदयः शुद्धविद्या प्राकृताण्डे चैतन्यस्य उदयः भवति ईश्वरः और मायिकाण्डे तस्य उदयः भवति सदाशिव अवस्था इत्यस्य संक्षिप्तः अन्वयः। इदानीं वृत्तिं पठ्यते। इदानीं पक्षान्तराश्रयणेन इन्द्रियदेहात्मनि तस्य किञ्चित् श्लोकार्धः अपि अच्छा श्लोकार्धः जातः किं जाता स्वामिपदः परार्धः उत्तरार्धः हाँ ते रूपधीरतिरहस्यतमं गुरूणां हाँ हाँ एवं त्रैरूप्यं तत्तत् चित्शक्तेः चिदेः प्राकृत मायिक पार्थिव प्राकृत मायिक अंडेषु चैतन्यस्य चित्शक्तेः यत् उदयः भवति तेन उदयेन शुद्ध विद्या ईश्वर और सदाशिव दशाः आविर्भवन्ति इति गुरूणां रहस्यं। जी जी गुरूणां रहस्यं नाम ये येषां क्रमे एवं भवति। जी जी विरूपाक्षपञ्चाशकादौ अपि एतेषाम् अण्डानां वर्णनं वर्तते। अच्छा अच्छा किन्तु तत्र चैतन्य इति अस्य संसर्गेण उदयेन शुद्धविद्या ईश्वर सदाशिव दशानाम् उद्भवः इति मन्ये नास्ति। जी गुरूणाम् एतेषाम् अतिरहस्यतमं गुरूणां त्रैरूप्यधीरतिरहस्यतमं गुरूणाम् एवमपि ऊहा भवति त्रिधा अंडेषु यथा अत्र अस्माभिः प्राकृत मायीय और प्राकृत पार्थिव प्राकृत मायीय इति त्रिविधेषु अंडेषु चैतन्याधानेन किं भवति शुद्धविद्या ईश्वर सदाशिवानाम् उदयः भवति। एतावता ये गुरुमुखादेव अधिगम्यः रहस्यः अत्र स्वपार्श्वात् किमपि न योजनीयम्। गुरूणां रहस्यत्वात् यथावत् अस्य ऊहा भवति। इदानीम् अस्य वृत्तिं पठ्यते। जी बहिरिन्द्रिय विषय रूपे पार्थिवाण्डे यश्चिदुदयः चिद्व्याप्तिः शुद्ध विद्यायाम् इंद्रिय प्रकार ये बहुतां माइक इत्यस्मिन् अवष्टम्भः आयाति सतीशा जी एतेषां माइक यन्त्रे अवष्टम्भः भवति। जी स्वामिनः अतिथयः आगताः अतः मया म्यूट् कृतमस्ति। शोभनं ये राम सलाई मामवागाः पठन्तु। शादेः मया एव पठ्यते भवतां मम ध्वनिः तत्र समायाति किम्? आयात संचरणः ये शादेः रहस्यं गुरुमुखादेव वेद्यं। जी शादेः शकारः एवं मोहनीयं शकारः भवति पार्थिवाण्डं शकारः भवति प्राकृताण्डं सकारः भवति मायिकाण्डम् एवं एतेषु स इति आकारेण भगवती चित्शक्तिः इदानीम् एतासु अवस्थासु चैत्य बहुलासु अवस्थासु इदानीं भगवती चिदात्मिका उदयति अर्थात्
उदैति एवं त्रैरूप्यधीः त्रिविधाया बुद्धिः जन्यते अहंता इदन्ता तारतम्येन इदमहम् इदमिदम् इदमहम् अहम् अहमिदम् अहमिदम् अहमहम् इत्याकारक चतुर्धाया धी अर्थात बुद्धिः उत्पद्यते तद्गुरूणाम् अतिगोपनीयं रहस्यम् सहि खलु बिन्दुदयः शुद्धविद्यायामपि पार्थिवाण्डे प्रमातृस्थानीयपवर्गः सम्बन्धौ अनेन त्रिपुट्यां नित्यं तत्सम्बन्धनियमात् अतस्त्यक्तसङ्कोचे पार्थिवाण्डे चतुर्वर्णरूपस्य सवर्गस्य सम्भवः एवं च टीकाकारेण वृत्तिकारेण पार्थिवाण्डादौ एव चतुर्वर्णानां सम्भवः इति लिखितम् तत् अत्र किञ्चित् मतभेदः वर्तते वृत्ति इत्यस्य केवलं मूलसूत्राणां सम्यक् अवबोधनम् एव तावत् तात्पर्यं भवति कथं रामसलाई वृत्तिः तादृशं प्रमाणं न भवति वृत्तेस्तु केवलं मूलसूत्रस्य जी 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 तदेव तदेव अत्र स्खलनं सम्भाव्यते एतासु दशासु सकारादीनां शवर्गाकारेण परिणतवस्था शुद्धविद्या प्रमातरे भेद शिरोदर्शनोपलब्धन्त इति मुख्यया वृत्त्या ईश्वरस्यैव शिवजाग्रत पशुजाग्रत चक्र संश्लेषः शिवजाग्रत जाग्रत चक्र संश्लेषः शिवस्य ईश्वरस्यैव भवन्ति शक्तेः शिवस्य च न भवन्ति इति वृत्तिकारस्य मतं शुद्धविद्यायास्तु अपरिणतविवेकानाम् अंगीकाराय पाक्षिकः तत्संश्लेष इत्यलम् शुद्धविद्यायाः अपरिणतविवेकानां तत्र शुद्धविद्यायाम् अविवेकः अहमर्थतादात्म्यादीनां यत् तत्र सम्यक् न भवति आविर्भावः तत्र पाक्षिकस्तत्संश्लेषः तत्र ईश्वर पशुजागर शिवजागर इत्यनयोः संश्लेषः पाक्षिकम् अर्थात् अंशतः एव भवति कार्ष्ण्येन यः प्राकृते अंडे चिदुदयः शवर्गाकारेण संकोचत्यागः स पुनरीश्वरतः किल प्राकृतंडे यत् चैतन्यस्य उदयः शवर्गाकारेण संकोचत्यागः चिदुदयः अत्र चिदुदयः पुरा अनेन वृत्तिकारेण शवर्गाविर्भावः एव प्रोक्तम् चिदुदयः जी जी अस्माकं मते तो तत् ईश्वरदशा एव तावत् अत्र उपपत्तेः प्रतिभासमात्र गम्यत्वात् अत्र यः चित् इत्यस्य चितेः उत्पत्तिः अत्र केवलं प्रतिभास एव किल इति साम्प्रदायिकम् ऐतिह्यम् ईश्वरदशायाम् ईश्वरदशा भवति समधृततुलपुटान्यायेन चित्चैत्ययोः समभावः तत्र यदि उदैति इति पदम् औपचारिकं भवति इत्येव मन्ये अत्र अभिप्रेतमस्ति अत्र पवर्गस्य शवर्गाकारेण संकोचित्याग एवं अभ्यूह पवर्गस्य शवर्गाकारेण संकोचित्यागः कथं यदि मकारस्य औष्ठ्यवर्णस्य तत्र स्थानि सामान्यात् पवर्गस्य शवर्गाकारेण संकोचित्यागः मकारस्य औष्ठ्यवर्णस्य संकोचित्यागः कंठ्यवर्ण्यो हकार इति स्वभावः अच्छा पकारस्य प्रकृतिवर्णस्य हकारे चित्पदे अंतर्भावः हकारादिवर्णत्रयस्य शकारादिवर्णत्रये युक्तिरुच्यते ये मकारस्य औष्ठ्यवर्णस्य संकोचित्यागः कंठवर्णो हकार इति स्वभावः
पवर्गस्य षवर्गाकारेण संकोचित्यागः पवर्गे हकारस्य एव कण्ठ्यवर्णस्य हकारस्य संकोचः पवर्गः कथं भगवन् जी जी सैव पवर्गः मकाराः ओष्ठसम्बन्धी इदानीं त्यक्तसङ्कोचः कण्ठ्यवर्णः हकारः भवति अच्छा एवं पकारस्य प्रकृतिवर्णस्य हकारे चित्पदे अन्तर्भावः हकारादिवर्णत्रयस्य षकारादिवर्णत्रये द्वे युक्तिरुच्यते हकार बकार भकाराः जी बकार भकाराः जलाग्निवायवः षष्ठसः रसाकाराश्च तथा अतः पकारादिसङ्कोचित्यागरूपत्वं षकारादीनां पवर्गस्य एकैकस्य वर्णस्य श ह इत्यादि रूपेण संकोचित्यागेन ऊष्माणाः निष्पद्यन्ते इति एभ्यः साधितम् जी जी समानत्वप्रतिपादकत्वात् षकारादीनां जलादिप्रतिपादकत्वम् वैपरीत्याभावे विमर्शे स्फुटं पकारादीनां रूपमुच्यते अल्पप्राणो वर्ग प्रथमवर्णः अल्पवृत्तिश्चेत् इतरभूतापेक्षया पृथ्वी अतस्तत्प्रतिपादकः अल्पवृत्तिः वृत्तिः नाम अत्र व्यापकत्वविवेक्षया अच्छा अच्छा महाप्राणो वर्गः तृतीयः यवर्णः पृथिव्यपेक्षया महावृत्तिः च जलम् तत्र पञ्चदशी वेदान्तेषु पृथिवी जल इत्यादीनाम् उत्तरोत्तरं सूक्ष्मत्वं व्यापकत्वं च उच्यते प्रतिपाद्यते वेदान्तेषु अच्छा अच्छा नादवान् मकारः नादवान् तृतीयः वर्णः महाप्राणान्नादो अधिकवृत्तिः इदानीं वृत्तिः सूक्ष्मत्वव्यापकत्वतारतम्येन कस्य अधिकं वृत्तिः इति पृथिव्यादीनां पृथिवीम् आरभ्य आकाशान्तानां पकारादि महाप्राण अल्पप्राण इत्यादि रीत्या साध्यते तत्र साम्यत्वेन एव एतेषां तत्तत् बीजात्मकत्वं भवति एतेषां जलादधिकवृत्तिः महाप्राणान्नादो अधिकवृत्तिः महाप्राणान्नादः अधिकवृत्तिः जलादधिकवृत्तिः च अग्निः अतः स तत्प्रतिपादकः महानादः अग्निप्रतिपादकः नादवान् घोषवांश्च वर्गचतुर्थवर्णः केवलनादः नादवतो घोषवान् अधिकवृत्तिः अग्नेरधिकवृत्तिश्च वायुः अतस्तत्प्रतिपादकः ये सम्यक् बुद्धौ समायाति रामसलाई महाभाग आयाति ध्वनिः आयाति स्वयंप्रदा पकारादिवर्णानां जी जी एतेषां वृत्ति इति अधिकवृत्तेः अधिकत्वतारतम्येन एतेषां पृथिव्यादीनां और घोषनाद घोष इत्यादीनां तेषां समन्वयः क्रियते तत्र शिवानन्दनाथ वृत्तिकारेण अतः वृत्तिश्च वायुः अतस्तत्र उक्तसकलधर्मसंसृष्टिरूप पवर्गपञ्चमं मकारः पवर्गपञ्चमम्
पाठः पवर्गपञ्चमं समीचीनं पवर्गपञ्चकं वा समीचीनं? वर्ग पंचमा इति समीचीनं पंचमम् इति पाठः स्वामिपद पंचमम् उपकारः पंचकं पंचकमिति समीचीनं भवति। अधिकवृत्तिराकाशः एनं पठ्यताम्। पृथिव्यादिभ्यः अधिकवृत्तिराकाशः आकाशः पृथिव्यादिभ्यः अधिकवृत्तिः। वृत्तिः यत्र यथा सूक्ष्मत्व व्यापकत्व तारतम्येन अधिक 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 आधिक्यं भवति तदैव अत्र वृत्तिः इति पदेन निर्दिष्टम्। पृथिव्यादिभ्यः चतुर्भ्यो अधिकवृत्तिराकाशः पंचमवर्णः मकारः आकाश प्रतिपादक इति। अच्छा अच्छा। अतः फकारादि प्रतिपाद्य तत्व प्रतिपादकतया संकोचित्याग रूपत्वात् च शकारादयः फकारादि परिणति रूपा इति लभ्यन्ते। यत् तुरीय संबंधी ऊष्माणाः सन्ति शकारादयः तयैव जागृतावस्था यतो हि शिवस्य जागृतावस्था शिवजागृत इत्यस्य पशुजागृत इत्यस्मिन् अन्तर्भावः भवति। शिवजागृत इत्यस्य पशोः तुरीयेऽपि अन्तर्भावः भवति। एनं अनया युक्त्या अत्र पकार पवर्गस्य अर्थात् पृथिव्यादिपञ्चकस्य शवर्गस्थानीयस्य तुरीयदशा प्रतिपादकानां शकारादीनां समन्वयः कृतम्। शोभनम्। ईश्वरस्य विश्वमय प्रकृत्य विमानलक्षणत्वात् त्यक्तसंकोचं प्रकृत्यन्नमीश्वरपदत्वम् अर्हति इत्यभिप्रायः। इदानीम् अस्य मुख्यं प्रयोजनं प्रकृति प्राकृतं अण्डत्रयेषु त्रिषु अण्डानां तत्तत् शुद्धविद्यादि समन्वयः कथं भवति इति इदानीं युक्त्या स्थाप्यते प्रतिपाद्यते समन्वीयते। मायिकाण्डस्य मायिकी अण्डे चिदुदयः प्रकृत्यण्डम् ईश्वरपदम् अर्हति इति भावः। कथं विश्वमय प्रकृत्यभिमानलक्षणत्वात् त्यक्तसंकोचम् अर्थात् शकारवाच्यः ईश्वरः शकारवाच्यः तालव्यशकारवाच्य ईश्वरः तत्पदम् अर्हति। यो मायिकेण्डे चिदुदयः स तु सदाशिवः सा तु सदाशिवता। मायिकेण्डे यच्चिदुदयः भवति तस्य सदाशिवत्वं मायिकाण्डस्वप्नस्य आत्मप्रकाशपदत्वात् सदाशिवस्य विश्वात्मलक्षणत्यक्तसंकोचो मायाण्डः सदाशिवपदम् इति स्पष्टम्। शादेः सकारादेः शकारादिवर्णचतुष्टयस्य त्रैरूप्यधीः पृथिव्यण्डे प्रकृत्यण्डे मायाण्डे च सिद्धस्य त्रैरूप्यस्य ऐकरूप्ये सति एव स्थानकृतवैचित्रैविध्यस्य यकारादिविवेकः। शकारादिवर्णचतुष्टयस्य त्रैरूप्यधीः शकारस्य तालव्यशकारस्य दन्तीसकारस्य येषु पृथिव्यण्डे प्रकृत्यण्डे मायाण्डे एतावता साधितम्। स्पष्टम्। तस्य सिद्धे जाते त्रैरूप्यस्य ऐक्यरूप्ये सति एव इदानीं तेनैव त्रिधा भवति अस्य व्यवस्था इति न ऊहनीयं। त्रिस्त्रिषु अपि ऐकत्वेन ऐक्यरूप्यत्वे सति एव स्थानकृत त्रैविध्यस्य यादि विवेकः। नो चेत् यरलवा इति स्वप्नावस्था सम्बन्धीनाम् अन्तस्थानां तर्हि विवेकः भविष्यति यदि एतेषाम् ऐक्यरूप्यत्वं साधित ये किमस्ति भवतां पाठः?
आदितहि शुद्ध विद्यादि दशा विवेक प्रस्तावे गुरूणां रहस्यतमम् अतिरहस्यम्। येषु ये अवस्थात्रयविवेकं कुर्वन्ति तेभ्यः सादि विरमेत शब्दात् अस्य ऊहा श्रीमद्भागवते सप्तदशमे स्कन्धे वर्तते। मनसि इन्द्रियाणि मनस्यूर्मो वाचि वैकारिकं मनः। वाचि वैकारिकं मनः वाचं वर्णसमाम्नाये तमोंकारे स्वरे न्यसेत्। ओंकारे बिंदौ नादेतु तं च प्राणे महत्युमम्। एवं ओंकार आत्मयाजी उपशांतात्मा आत्मस्थो न निवर्तते। य एवं विधः अंतरंगः बहु नादानुसंधानादि और अनाहत शब्द अस्य किं नामधेयः नादानुसंधान पाठवेन येन अंतरंगतमा अवस्था सम्यक् परिचिताः तेभ्यः अक्षरशः विद्वान् विरमेत शब्दात् वर्तते नव। एवं विद्वान् विरमेत शब्दात्। अतः स्थूले शब्दात् विरमेत शब्दात् स्थूलेक्षिकया शब्दात् इति पदस्य वेदात् विरमेत। वेदानां त्रैगुण्य विषया वेदानि त्रैगुण्योहार्जुन इत्यादिवत् वेदात् विरमेत। किन्तु रहस्य पक्षे शब्दजातात् तो शब्दात् कथं विरमेत? वाचि वैकारी वाचं वर्ण समाम्नाये वाचं वर्ण समाम्नाये वाक् वर्णान् आश्रित्य एव प्रवर्तते वाक् शक्ति। कथं भगवान् वर्ण व्यतिरिक्ता वर्णादि संपर्कमन्तरेण किं वाचां प्रवृत्तिः भवति क्वापि न भवति। तो तत्र शुद्ध विद्यादि दशायाम् एते अहम् इदन्ता तारतम्याम् उत्तरतुं किं क्रियते? नादश्रवणपूर्वकं षकारादि वर्णाक्षराणां चिन्तनं क्रियते। गीतासु अपि वर्तते न किञ्चित् अपि चिन्तयेत्। न किञ्चित् न किञ्चित् अपि चिन्तयेत्। किं वर्तते? यतो यतश्निश्चरति निश्चञ्चलं ततस्ततः नियम्येत आत्मन्येव वशं नयेत्। अस्य अग्रे किं भवति? बुद्ध्या आत्मसंस्थं मनः कृत्वा न किञ्चित् अपि चिन्तयेत्। बुद्धि गृहीतया धृत्या शनैः शनैः उपरमेत्। उपरामानन्तरं किं क्रियते? उपरत्यानन्तरं मनः आत्मसंस्थं क्रियते। आत्मसंस्थं मनः कृत्वा न किञ्चित् अपि चिन्तयेत्। यतो हि चिन्तनं शब्दम् आश्रित्य एव भवति। अत एव शब्दात् विद्वान् विरमेत शब्दात्। एवं अकारादिवर्णेन अत्र अकारः अवर स्वराः सुषुप्त्यवस्था पराः भवन्ति। तत्र सहजं एव। किन्तु षकार शकार सकार इत्येभ्यः जागृत स्वप्न सुषुप्ति स्थानीयं पार्थिवं प्राकृतं मायेयम् अंडं व्याप्य श श स दन्ति तालव्य मूर्धन्य तालव्य दन्ति इति अक्षराणाम् अन्वयेन जागृत स्वप्न सुषुप्ति अवस्था संबंधी अंडत्रयं लंघयेत। एभ्यः परतरः भूयात्। परतरः तर्हि भविष्यति यदि एतेषां भेदः कल्पितं स्यात्। एतेषां त्रिश्रीणां भेदः कथं कल्पितम्? अर्थात् तत् अग्रे यकारादि यरलवानां सम्बन्धात् एतेषां समन्वयः कृत्वा ऐक्यं साध्यते। सति एव त्रैरूप्यस्य ऐक्यरूप्ये सति एव स्थानकृत त्रैविध्यस्य यादेर्विवेकः। स्थानकृत त्रैविध्यानाम् एव यरलवानां यादित्रयाणां यरलवानां विवेकः भवति। सादितहि अग्रे किं लिखितं रामसलाई? शुद्ध विद्यादि दशा विवेक प्रस्तावे गुरूणां रहस्यतमम् अतिरहस्यम्। रहस्यतमम् अतिरहस्यम्। ये तरप्तमप् इत्यनेन पुरा एकवारं गुरूणां रहस्यं गोपनीयम् एकवारं प्रोक्तं, द्वितीयवारं प्रोक्तं
गुह्यतरम् इति वरं रहस्यतमम् अत्र तरप्तमप् इत्यनेन अस्य गोपनीयत्वतारतम्यं सूचितं वर्तते। इदानीं शवर्गेकवर्गस्य देहप्रतिपादकलकारस्य शङ्का त्यागरूप अत्र शङ्का इति सङ्कोचपर्यायः त्यागरूपवर्णादर्शनात् तद्दर्शनोपपत्तिमाह। इदानीं शवर्गे इतर अवस्थानां सम्बन्धात् ऊष्माणेषु सर्वेषाम् एव वर्णानां पवर्गादीनां तत्र सङ्कोचित्यागेन श सा इत्यादीनां निष्पत्तिर्भवति इति तावता प्रतिपादितं। किन्तु शवर्गे कवर्गस्य देहप्रतिपादकलकारस्य शङ्का त्यागरूपवर्णादर्शनात् तत्र देहादिप्रतिपादकः लकारः अस्य शङ्का न भवति, अस्य सङ्कोचः न भवति, सङ्कोचित्यागः न भवति। तत् अत्र कथं साधनीयम् इति वीप्सायां तद्दर्शनोपपत्तिं आह। कः स्यात् हकार हृदि लश्च वकार गर्भे। स्वयंपदा किमपि बिन्दुदये पूर्वं किञ्चित् पूर्वं बिन्दुदये विशति सर्ग इमं तथैव। बिन्दुदये सर्ग इमं तथैव। बिन्दुदये विशति सर्ग इमं तथैव। उदये तमथसोऽपि पदे तदन्तः। सर्गोदये तमथसोऽपि पदे तदन्तः। अग्रे कः स्यात् हकार हृदि लश्च वकार गर्भे। बकार गर्भे वकार गर्भे प्रकृतिसर्गमुखे विभक्ता। बाह्येतुचित् प्रकृतिसर्गमुखे विभक्ता। बिंदु विसर्गयोः एक बिंदोः उदये सति विशति सर्गे विसर्गे अस्य प्रवेशः भवति। सर्गोदये तमभसोऽपि पदे तदन्तः। एवं यदानीं बिन्दोः सर्गस्य विसर्गस्य उदयः भवति तदानीं बिन्दुः विसर्गे प्रविशति। कः स्याद् हकार हृदि लश्च वकार गर्भे। कः भवति हकारस्य हृदये लकारः आदौ बिन्दुः विसर्गयोः अन्योन्य एकस्य उदये सति तस्य अन्योन्यस्मिन् प्रवेशः एकैकस्य उदये सति तयोः अन्योन्यप्रवेशः उक्तम्। इदानीं श्लोकार्धेन कः स्यात् हकार हृदि ककारः हकारस्य हृदये भवति लश्च वकार गर्भे लकारः वकारस्य गर्भे भवति। बाह्ये तु चित् प्रकृतिसर्गमुखे विभक्तः अन्तःपदं भवति तत् चतुरङ्गमैक्यात्। एवं बाह्यपदं चित् प्रकृतिसर्गमुखे चित् विभक्ता भवति। अन्तःपदे तत् अविभक्ता भवति, ऐक्यं भवति। तत् चतुरङ्गमैक्यात् चित् चैत्ययोः करुणसीमन्यपि भावितैक्यम्। एवं बिन्दु विसर्गयोः अन्योन्य प्रवेशः तदनन्तरं ककार हकारयोः लकार वकारयोः अन्योन्य गर्भे प्रवेशः और चित् प्रकृतिसर्गमुखे चित् इत्यस्य बाह्ये विभागः अर्थात विभागः अन्तःपदं भवति तत् चतुरङ्गमैक्यात्। अन्तःपदे तस्य ऐक्यात् चतुरङ्गं चित् चैत्ययोः चतुरङ्गं भवति। करुणसीमन्यपि भावितैक्यं तत्सर्वं करणसीमनि इति शोभनं करुणनि करणसीमन्यपि भावितैक्यम्। एवं उभयोः ऐक्यं करणसीमनि अर्थात् यत्र इन्द्रियाणां स्वे स्वे कारणेषु लयं भवति तत्रापि तत्र एवं विधम् ऐक्यं भावनीयम्। पञ्चाङ्गकं भवति बाह्यपदं प्रकृत्यां चिदुवह्निगर्भकुहरात् अथ निर्गतायाम्। इतः परं श्वः चलिष्यति पाठः। जी स्वामी। पंचाशद्वर्णभेदैर्विहितवदनतो पादयत्कुक्षिवक्षो देशां भास्वत्कपरदा कलितशशिकलां
अक्षस्रकुम्भचिन्ता लिखितवरकरां लिखितकरां तीक्ष्णाम् अच्छाकल्पाम् अतुष्टस्तनगगनपरां भारतीं तां नमामि। तुमस्त्वां वाचमव्यक्तां हिमकुन्देन्दुरुचिषां कदम्बमालां विप्राणां मापादतललम्बिनीं नारायण प्रणम्यन्ते।